हरि ओम। देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयं देहि यशो देहि दुषो देहि। सम्माननीयाः गणसंयोजकाः गणसंरक्षकाः परामर्शकाः अथ च एमां श्रोतुमिच्छन्ति ते श्रोतारः। यथा भवन्तः जानन्ति यदद्य कारकप्रकरणे कारकप्रकरणस्य द्वितीयाकारकस्य यत् गतिबुद्धि सूत्रं विद्यते तत् सूत्रमेवद्य विवेचनीयमस्ति। अतः साक्षादहं स्वकीयं विषयमेव उपस्थापयामि। महोदयाः, गतिबुद्धि प्रत्यावसानार्थ शब्दकर्माकर्मकाणां मणिकर्ता षणौ इत्यस्मिन् सूत्रे चत्वारि पदानि सन्ति। गतिबुद्धि प्रत्यावसानार्थ शब्दकर्माकर्मकाणाम् इत्येकं पदम्, अणौकर्ता अणिकर्ता इति द्वितीयं पदं, स इति तृतीयं पदम्, अथ च अणौ इति चतुर्थं पदम्। एवम् आहत्य चतुष्पदात्मकम् इदं सूत्रम्। अस्य सूत्रस्य सारांशः कः विद्यते, अस्य सूत्रस्य व्याख्यानस्य च कः सारांशः विद्यते इति मनसि निधाय पूर्वमहं सारांशमेव उपस्थापयामि। तत्र प्रथमः पक्षः विद्यते यद् अस्मिन् सूत्रे कः समासः, अथ च इदं सूत्रं विध्यर्थकत्वमस्ति इति केचन कथयन्ति, अथ च इदं सूत्रं इदं सूत्रं नियमार्थकः इति विद्यते इति कश्चन कथयन्ति, अथ च नियमार्थत्वे विध्यर्थकत्वे च किं बीजं किं कारणं येन कारणेन प्राच्याः इदं सूत्रं नियमार्थत्वेन स्वीकुर्वन्ति, प्राच्याः इदं सूत्रं विध्यर्थकत्वेन स्वीकुर्वन्ति, नव्याश्च नियमार्थत्वेन स्वीकुर्वन्ति। तत्र पूर्वमहम् अस्मिन् सूत्रे कः समासः भवति, सूत्रघटकेषु पदेषु मध्ये कः समासः इति पूर्वमहं समासम् उपस्थापयामि। तत्र गतिश्च बुद्धिश्च प्रत्यावसानञ्च येषां तानि गतिबुद्धि प्रत्यावसानानि। गतिबुद्धि प्रत्यावसानमेव अर्थः येषां ते गतिबुद्धि प्रत्यावसानार्थाः। शब्दः एव कर्म येषां ते शब्दकर्माणः। अविद्यमानं कर्म येषां ते अकर्मकाः। गतिबुद्धि प्रत्यावसानार्थश्च शब्दकर्माणश्च अकर्मकाश्च इति गतिबुद्धि प्रत्यावसानार्थ शब्दकर्मा कर्मकाः तेषां गतिबुद्धि प्रत्यावसानार्थ शब्दकर्मा कर्मकाणाम्। अणौकर्ता इति अणिकर्ता सः अणौ। एकः खलु नियमः यत् द्वन्द्वान्ते द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकमभिसम्बध्यते। अस्मिन् नियमे यः अन्तशब्दः पठितः सः अन्तशब्दः समीपवाचकः। सामीप्यञ्च क्वचित् पूर्वत्वेन क्वचित् च उत्तरत्वेन। अत्र सामीप्यञ्च उत्तरत्वेन गृह्यते। तथा हि अत्र गतिश्च बुद्धिश्च प्रत्यावसानञ्च एतेषां पदानां गतिश्च बुद्धिश्च प्रत्यावसानञ्च इति विग्रहे सति पदत्रयाणां द्वन्द्वसमासः जातः, इतरेतरयोगद्वन्द्वः जातः। द्वन्द्वसमासनिष्पन्नं यत् प्रातिपदिकं विद्यते तद् प्रातिपदिकाव्यवहितोत्तर अन्ते अर्थशब्दः। अतः अर्थशब्दस्य द्वन्द्वघटकेन प्रत्येकेन पदेन सह अन्वयः। तथा च सूत्रार्थः भवति यत् गत्यर्थकाः ये धातवः बुद्ध्यर्थकाः ये धातवः प्रत्यावसानार्थकाश्च ये धातवः तेषां धातूनाम् अण्यन्तावस्थायाः यः कर्ता तस्य कर्तुः ण्यन्तावस्थायां कर्मसंज्ञा भवति। एवमेव अकर्मका शब्दकर्माणः अर्थात शब्दः एव कर्म येषां ते शब्दकर्माणः
शब्द कर्मकाः ये धातवः सन्ति अथवा शब्द कर्मकः यः धातुः विद्यते तस्य धातोः अपि अन्यन्तावस्थायाः यः कर्ता तस्य अण्यन्तावस्थायां कर्म संज्ञा भवति। एवमेव ये धातवः अकर्मकाः सन्ति अविद्यमानं कर्म येषान्ते अकर्मकाः, अतः ये धातवः अकर्मकाः सन्ति तेषामपि धातूनां अन्यन्तावस्थायाः यः कर्तुः यः कर्ता तस्य कर्तुः अण्यन्तावस्थायां कर्म संज्ञकं भवति। एकेन उदाहरणेन पूर्वमहं स्पष्टं करोमि। यथा देवदत्तः ग्रामं गच्छति, गच्छन्तं देवदत्तं यज्ञदत्तः प्रेरयतीति यज्ञदत्तः देवदत्तं ग्रामं गमयति। अत्र हि धातुः विद्यते गम धातुः। गम धातोः यदा णिच् प्रत्ययोत्पत्तिः भवति, णिच् प्रत्ययः जायते हेतुमति च इत्यनेन सूत्रेण तदा गम इति धातुः भवति। तो गम इत्यत्र णिच् प्रकृतिभूतः यः धातुः गम धातुः तस्य धातोः कर्ता विद्यते देवदत्तः ग्रामं गच्छति इत्यत्र देवदत्त रूपः कर्ता तस्य कर्तुः ण्यन्तावस्थायां कर्म संज्ञा भवति। अतः यज्ञदत्तः देवदत्तं ग्रामं गमयति इत्यादि लक्ष्याणां साधुत्वं भवति। अत्र हि पूर्वम् उपस्थाप्यते यद् शब्दः एव कर्म येषान्ते शब्दकर्माणः अथ च न अविद्यमानं कर्म येषान्ते अकर्मकाः। अत्र उभयत्र कर्मपदेन किं गृह्यते? यतो हि व्याकरणे द्विधा स्थितिः विद्यते। क्वचित् कर्मशब्देन पारिभाषिकं कर्म गृह्यते, पारिभाषिकस्य कर्मणः बोधः जायते संज्ञापरकः, पारिभाषिकं च तत्कर्मस्ति यस्य कर्म संज्ञा भवति। अथ च क्वचित् कर्मशब्देन क्रियायाः बोधः जायते, यौगिकस्य बोधः जायते। यथा कर्तरि कर्म व्यतिहारे इत्यस्मिन् सूत्रे कर्मपदेन क्रिया गृह्यते। तत्र कारणमिदमस्ति किमर्थं तत्र कर्तरि कर्म व्यतिहारे इत्यस्मिन् सूत्रे कर्मपदेन क्रियायाः ग्रहणं किमर्थं भवति, तत्र कारणं किमस्ति इति जिज्ञासायां तत्र पदद्वयं कारणम्। एकञ्च पदं व्यतिहारीति शब्दः, अपरञ्च पदं कर्तरीति पदम्। तत्र कर्तरीति पदं कथं कारणं भवति यत् तत्र कर्मपदेन क्रियायाः ग्रहणं? तत्र भवन्तः विचारयन्तु। कर्तरि इति सप्तम्यन्तं पदं, कर्तृपदोत्तर्या सप्तमी, तस्याः निष्ठत्वमर्थः, अतः कर्तृनिष्ठः अथवा वृत्तित्वमर्थः कर्तृवृत्ति। तो कर्तृवृत्ति कः भवति? कर्तृवृत्ति क्रिया एव भवति। कर्तृवृत्ति कर्म न भव, पारिभाषिकं यद् कर्म विद्यते तद् कर्तृवृत्ति न भवति। कर्तृत्व कर्मणोः परस्पर विरोधात् यस्मिन् काले यस्य कर्तृसंज्ञा भवति तस्मिन्नेव काले तस्य कर्म संज्ञा न भवति। अतः कर्तृत्व कर्मणोः परस्पर विरोधात् विरोधात् अत्र कर्मपदेन क्रियायाः एव ग्रहणं कर्तव्यम्। एवमेव व्यतिहारः शब्दः विद्यते। व्यतिहार पदस्य अर्थः अस्ति यद् विजातीयानां या क्रिया सा एव व्यतिहारः। यथा अन्यस्य योग्यं कार्यम् अन्यं करोति, तत्र अन्यस्य योग्यं कार्यम् अन्यं करोति, तत्र कर्मणः व्यतिहारः न भवितुमर्हति, क्रियायाः एव व्यतिहारः भवितुमर्हति। एवं रीत्या कर्तरिपद सामर्थ्यात् अथ च व्यतिहारपद सामर्थ्यात् कर्तरि कर्म व्यतिहारे इत्यस्मिन् सूत्रे कर्मपदेन क्रियायाः एव ग्रहणं भवति। एवमेव वेह शब्द कर्मणः इत्यस्मिन् सूत्रे यत् कर्मपदं निहितं विद्यते तेन कर्मपदेन
पारिभाषिकस्य कर्मणः ग्रहणं भवति, अर्थात तत्र कर्मपदं कर्म संज्ञा परम कारकत्व व्याप्य भूताया कर्म संज्ञा तत् कर्म संज्ञा परम। कारणं किमस्ति? यद् वेह शब्द कर्मणः इदं सूत्रं विपूर्वकस्य क्री धातोः आत्मने पदं विधीयते। तत्र यदि कर्म पदेन क्रिया गृह्यते तदा शब्दन रूप क्रियायां विपूर्वक क्री धातोः शक्तिरेव नास्ति। अतः तेन सूत्रेण विधीयमानस्य आत्मने पदस्य वैयर्थ्यापत्तिः स्यात्। अतः तत् आत्मने पद विधान सामर्थ्यात् वेह शब्द कर्माणः इत्यस्मिन् सूत्रे कर्म पदेन क्रियायाः ग्रहणं भवति। एवं रीत्या यदा अयं निर्णयः जातः यद् व्याकरणे क्वचित् कर्म पदेन यौगिकस्य क्रियारूपस्य ग्रहणं क्वचिच्च पारिभाषिकस्य कर्मणः ग्रहणं तदा स्वयमेव जिज्ञासा उदेति यदस्मिन् सूत्रे कर्मपदेन कस्य ग्रहणं भवितुमर्हति, कर्मपदेन किं बोध्यते, क्रियायाः ग्रहणम् अथवा पारिभाषिकस्य कर्मणः ग्रहणमिति। एवं मनसि यदा जिज्ञासा समुदेति तदा अवश्यमेव विचारणीयः। तत्र निष्कर्षरूपेण अहं कथयामि यदत्र कर्मपदेन पारिभाषिकस्य कर्मणः ग्रहणं भवति, अर्थात् कर्म संज्ञा बोधकं पदमत्र विद्यते। उभयोः पदयोः शब्द कर्मक इत्यस्मिन् पदे अथ च अकर्मणः अकर्मकाः इत्यस्मिन् पदेपि। कारणं किमस्ति? किं प्रमाणं यदत्र सूत्रे कर्मपदेन पारिभाषिकस्य कर्मणः ग्रहणं भवति? तत्र प्रमाणं कर्मग्रहणमेव विद्यते। प्रथमं प्रमाणमस्ति यद् कर्मग्रहणमेव। यतोहि यदि कर्मपदेन क्रियायाः एव विवक्षा स्यात् तदा अस्मिन् सूत्रे कारकस्य अधिकारः। कारकञ्च क्रिया निरूपितमेव भवति, अतः कारकाधिकारादेव क्रियायाः लाभः स्यात्। तदर्थ क्रियालाभाय सूत्रे कर्मग्रहणस्य वैयर्थ्यापत्तिः स्यात्। एवञ्च कर्मग्रहण सामर्थ्यात् कर्मपदेन अत्र कारकत्व व्याप्यभूताया संज्ञा कर्म संज्ञा तत् कर्म संज्ञा परम विद्यते। प्रथमं प्रमाणमस्ति। द्वितीयं प्रमाणञ्च इदमस्ति यदत्र यदि कर्मपदेन क्रियायाः एव ग्रहणम् इष्यते चेत् तदा देवदत्तेन पुत्रं क्रन्दयति। देवदत्तेन पुत्रं क्रन्दयति इत्यत्र देवदत्तस्यापि कर्म संज्ञा स्यात्। यतोहि कारणं किमस्ति? क्रन्द धातुः अकर्मक धातौ परिगणितः विद्यते। अथ च शब्दार्थकः तथा च शब्दार्थकत्वेन अत्र क्रियायाः ग्रहणं स्यात्। पुनः क्रियायाः एव ग्रहणं स्यात्। तदर्थं क्रियाग्रहणे सति पुनः अस्मिन् सूत्रे कर्मग्रहणस्य किं प्रयोजनं स्यात्? एवं रीत्या इदं वक्तुं शक्यते यद् कर्मग्रहणेन अत्र पारिभाषिकस्यैव कर्मणः ग्रहणं कर्तव्यं, न तु यौगिकस्य शब्दस्य। अपरमपि एकं प्रमाणमस्ति यद् यदि क्रियायाः ग्रहणं स्यात् तदा शत्रून् गमयत् स्वर्गम् इत्यादि स्थले स्वर्गस्य कर्म संज्ञा न स्यात्। यतोहि कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयस्यैव कर्म संज्ञा, न तु सामान्य कारक वृत्ति व्यापार प्रयोज्य फलाश्रयस्य। यदि क्रियायाः ग्रहणं स्यात् तदा कारक वृत्ति व्यापार प्रयोज्यः इत्यस्य अर्थः स्यात्।
कारकवृत्ति व्यापार प्रयुज्य फलाश्रयस कर्म संज्ञायाः अभावे अत्र स्वर्गादि पदानां कर्म संज्ञा न स्यात् एवं रीत्या अत्र इदमेव स्वीकर्तव्यं यदस्मिन् सूत्रे कर्मपदेन क्रियायाः एव कर्मपदेन पारिभाषिकस्यैव कर्मणः ग्रहणं कर्तव्यं न तु यौगिकस्य। अथ च इदमपि वक्तुं शक्यते यदि कर्मपदेन क्रियायाः रूपः यः अर्थः क्रियायाः यौगिकेन क्रियायाः रूपः यः अर्थः बुध्यते सः तस्य विलम्बेन उपस्थितिः भवति। पारिभाषिकस्य यदा ग्रहणं क्रियते तदा पारिभाषिकस्य रूढ्यर्थस्य अविलम्बेन उपस्थितिः भवति, शीघ्रतया उपस्थितिः भवति। अतः शीघ्रोपस्थितिकत्वरूप अनतरंगत्वम् आदाय पारिभाषिकस्यैव ग्रहणं कर्तव्यं न तु यौगिकस्य। यौगिकार्थकस्य उपस्थितिः विलम्बेन भवति, पारिभाषिकस्य च उपस्थितिः शीघ्रतया भवति। अतएव उक्तं योगात् रूढ़िर्वलीयसी, अर्थात यौगिक व्युत्पत्त्या यौगिक शक्त्या यस्यार्थस्य उपस्थितिः तस्य विलम्बेन उपस्थितिः जायते। अथ च रूढ़िना यस्य उपस्थितिः तस्य शीघ्रतया उपस्थितिः भवति। एवञ्च यस्य उपस्थितिः शीघ्रतया भवति तस्यैव ग्रहणं कर्तव्यं न तु अन्येषाम्। अतएव पारिभाषिकस्यैव कर्म संज्ञकस्यैव ग्रहणं भवति न तु यौगिकार्थस्य। एवं यदा इदं निर्णीयते यद् कर्मपदेनात्र पारिभाषिकस्यैव ग्रहणं। द्वितीयः विचारः अस्ति अस्मिन् सूत्रे यद् अण्यन्तावस्थायाः कर्ता यः कर्ता भवति तस्य कर्तुः ण्यन्तावस्थायां कर्म संज्ञा भवति। तत्र णिच विधायकं सूत्रद्वयम्। एकञ्च सूत्रं सत्यापपास इति, द्वितीयञ्च सूत्रं हेतुमति च इति। तत्र अणौ कर्ता अणिकर्ता तणिपदेन कस्य ग्रहणं? किं सत्यापपास इत्यनेन सूत्रेण अणिग्रहणं सत्यापपास इत्यनेन सूत्रेण यदणि विधीयते तस्य णेः ग्रहणम्, अथवा हेतुमति च इत्यनेन सूत्रेण यः णि प्रत्ययः विधीयते तस्य णि प्रत्ययस्य ग्रहणम् इति यदा मनसि शंका आगच्छति तदा अस्याः शंकायाः अस्य प्रश्नस्य अस्य विचारस्य च इदमेव उत्तरं यद् भक्षेर अहिंसार्थकस् इति वार्तिक निषेधारंभ सामर्थ्यात् अस्मिन् सूत्रे णिपदेन हेतुमति च इत्यनेन सूत्रेण विधीयमानः यः णिः प्रत्ययः तस्य णि प्रत्ययस्यैव ग्रहणं कर्तव्यं। कथमिति चेत् श्रूयताम्। भक्ष धातुः चुरादिगणे पठितः वर्तते। तत्र यदि चुरादिगण सत्यापपास इत्यनेन सूत्रेण विधीयमानस्य णि प्रत्ययस्य ग्रहणं स्यात् तदा भक्ष धातोः अन्यन्तावस्थायाः कर्ता एव न संभवति। यदा भक्ष धातोः अन्यन्तावस्थायाः कर्ता न संभवति तदा ण्यन्तावस्थायां कर्म संज्ञा निषेधाय अस्य वार्तिकस्य कावश्यकता। अर्थः निषेधार्थक वार्तिकारंभ भिया निषेधार्थक वार्तिकारंभ सामर्थ्यात् इदं कल्प्यते इदं निश्चीयते यदस्मिन् सूत्रे णिपदेन हेतुमति च इत्यनेन सूत्रेण विधीयमानः यः णि प्रत्ययः तस्यैव णि प्रत्ययस्य ग्रहणं कर्तव्यं स्वीकर्तव्यं च। अनन्तरं तृतीयः पक्षः अस्मिन् सूत्रे आगच्छति। उदाहरणानि प्रदर्श्यन्ते। अनन्तरं पूर्वं सूत्रविषयकः यः विचारः कृतः वर्तते सूत्रस्य यद् तात्पर्यं विद्यते तत् तात्पर्यं पूर्वम् उपस्थापयामि। अनन्तरं तु अस्य सूत्रस्य कानि उदाहरणानि भवितुमर्हन्ति तेषां
उदाहरणानां कथं साधुत्वं भवति इति इत्याकारकः विषयः अनन्तरं कथयिष्यामि। तो तत्र इदं सूत्रं नियमार्थकत्वं भजन्ति केचन, अथ च इदं सूत्रं विध्यर्थकत्वं भजन्ति केचन। तत्र येषां प्राच्यानां मते विध्यर्थकः, नव्यानां च मते नियमार्थकः इति पक्षद्वयम्। तत् अनयोः पक्षयोः बीजं किमस्ति इति मुख्यः विषयः। केन हेतुना किंच कारणं विद्यते यद् प्राच्याः इदं सूत्रं नियमार्थत्वेन स्वीकुर्वन्ति, नव्याश्च इदं सूत्रं प्राच्याः इदं सूत्रं विध्यर्थकत्वेन स्वीकुर्वन्ति, नव्याश्च इदं सूत्रं नियमार्थत्वेन अङ्गीकुर्वन्ति। तत्र बीजं किमस्ति? तत्र पूर्वं बीजं विचारणीयं वर्तते। तत्र बीजम् इदमस्ति यद् प्राच्यमते धातोः शक्तिः फले व्यापारे च, नव्यमतेपि धातुवाच्यौ फलव्यापारौ स्तः, किन्तु भेदः उभयोः मध्ये इदं वर्तते, भेदः अयं वर्तते उभयोर्मध्ये यद् प्राच्यमते खण्डशः शक्तिः विद्यते फले च व्यापारे च, नव्यानां मते फलावच्छिन्ने व्यापारे अथ च व्यापारावच्छिन्ने फले विद्यते इति कश्चन एकः सिद्धान्तः। द्वितीयः सिद्धान्तः अपि पूर्वम् उपस्थापनीयः, अनन्तरं नियमार्थपक्षस्य अथ च विध्यर्थपक्षस्य उपस्थापनं करिष्यामि। भुवादयो धातवः इदं सूत्रमपि धातुसंज्ञा विधीयते, अथ च सनाद्यन्ता धातवः इत्यनेन सूत्रेण अपि धातुसंज्ञा विधीयते। भुवादयो धातवः इत्यनेन एषां धातुसंज्ञा विधीयते, अथ च सनाद्यन्ता धातवः इत्यनेन सूत्रेण एषां धातुसंज्ञा विधीयते। उभयोः धातुसंज्ञयोः कः भेदः? तर्हि भेदः अयमेव यत् तत्तद्गणे पठिताः ये शब्दाः, ते शब्दाः यदि क्रियावाचकाः सन्ति तदा भुवादयो धातवः इत्यनेन सूत्रेण धातुसंज्ञा भवति। यथा पच इत्यस्य डुपचस्पाके अस्य धातोः धातुसंज्ञा भुवादयो धातवः इत्यनेन सूत्रेण भवति। किन्तु भुवादयो धातवः इत्यनेन सूत्रेण यस्य धातुसंज्ञा तत् धातुसंज्ञक प्रकृतिकः यदा हेतुमति च इत्यनेन सूत्रेण णिच प्रत्ययः क्रियते तदा णिच विशिष्टस्य धातुसंज्ञा सनाद्यन्ता धातवः इत्यनेन सूत्रेण भवति। अतः पच धातुः अथ च पचि धातु यदा णिच क्रियते तदा पच इति धातुः, यदा च णिच रहितः प्रकृतिभूतः तदा पच इति धातुः। अयमेव भेदः उभयोः सूत्रयोः तत्तदस्थले धातुसंज्ञा विधानस्य इति। ततः पुनश्च भवतु भुवादयो धातवः इत्यनेन सूत्रेण णिच प्रकृतिभूतस्य धातुसंज्ञा, णिच विशिष्टस्य च धातुसंज्ञा भवतु सनाद्यन्ता धातवः इत्यनेन सूत्रेण। किन्तु एकः अयमपि पक्षः विचारणीयः वर्तते यद् किं गम ग्रहणेन गम इत्यस्य ग्रहणं भविष्यति न वा, अर्थात् णिच प्रकृतिभूतः यः धातुः तेन धातुना णिज विशिष्टस्य ग्रहणं भविष्यति न वा इत्यस्मिन् पक्षे अस्ति कश्चन विचारः। संक्षेपेण अहं कथयामि यत् यद्यपि प्रकृतिग्रहणे ण्यधिकस्यापि ग्रहणम् इति एका परिभाषा विद्यते, यस्याः ज्ञापनं हेः अचङ् इति सूत्रघटक अचङ् पदेन भवति। तो प्रकृतिग्रहणे ण्यधिकस्यापि ग्रहणम् अस्याः परिभाषायाः इदमेव तात्पर्यं यत् णिच प्रकृतिभूतः यः धातुः तेन धातुना ण्यधिकस्य णिच विशिष्टस्यापि ग्रहणम्। अथ च इति एकं प्रमाणं।
द्वितीयं च प्रमाणं तद विरुद्धं प्रमाणं विद्यते यद न भाभूकम गमिप्यायिवे पाम इत्यस्मिन् सूत्रे एकं वार्तिकं पठितं वार्तिककृता यद ण्यंत भादीनाम उपसंख्यानं कर्तव्यम्। अर्थात सूत्रेण अणत्वस्य प्राप्ति णिच प्रत्ययानन्तरं न संभवति, अतः वार्तिकं पठितं ण्यंत भादीनाम उपसंख्यानम्। अनेन वार्तिकेन इदं प्रतीयते यद प्रकृति ग्रहणे ण्यधिकस्य ग्रहणं न भवति। तत्र पक्षद्वये किं मतं समीचीनं, कः पक्षः उचितः यदा उच्यते तदा अयमेव विचारः मम मनसि आगच्छति यत् प्रकृतिग्रहणे ण्यधिकस्यापि ग्रहणं ण्यन्तभादीनाम् उपसंख्यानं कर्तव्यम् इत्यादि विषये स्वरूपाश्रितं कार्यं वर्तते। अतः यत्र स्वरूपाश्रितं कार्यम् अस्ति तद् विषये प्रकृतिग्रहणे ण्यधिकस्यापि ग्रहणं भवति इति स्वीक्रियताम्। अस्मिन् पक्षे वार्तिकस्य संगतिः कथं तदा अनया रीत्या वार्तिकस्य संगतिः करणीया यद यदा धातु अनन्तरं णिच प्रत्ययः भविष्यति तदा णिच व्यवधानात् णत्वस्य प्राप्तिः नास्ति सूत्रेण, अतः वार्तिकस्य उत्थानं जातम्। अस्तु, एवं रीत्या किम् आगतं यद णिच प्रकृतिकेन धातुना णिज विशिष्टस्य धातोः ग्रहणं भवति यदा स्वरूपाश्रितं कार्यं भवति, किन्तु कर्म संज्ञा धातु स्वरूपाश्रितं नास्ति, किन्तु धात्वर्थ निमित्तिका वर्तते कर्म संज्ञा। अतः अतो अत्र प्रकृतिग्रहणेन ण्यधिकस्य ग्रहणं न भविष्यति। तो प्रकृतिग्रहणेन ण्यधिकस्य ग्रहणाभावे गम धातुः भिन्नः गमि धातुश्च भिन्नः। यदा णिच प्रत्ययः क्रियते गमि धातुः इति सम्पद्यते, गमि इति धातुः विद्यते, तदा गमि धातोः कः अर्थः? तो पूर्वं भवद्भिः श्रुतमेव यद् गम धातोः अर्थः उत्तरदेश संयोगानुकूल व्यापारः। अथ च णिच प्रत्ययस्यापि अर्थः व्यापारः विद्यते। व्यापारे एव णिच प्रत्ययस्य विधानं जातं। हेतुमति चैतन्येन सूत्रेण उक्तं यत् तस्मिन् अविधेये तस्मिन् वाच्ये णिज भवति। अतः णिच प्रत्ययस्यापि अर्थः व्यापारः एव। स च व्यापारः प्रयोजकनिष्ठः धातुनिष्ठः यः व्यापारः, धातुवाच्यः यः व्यापारः सः प्रयोज्यनिष्ठः इति अन्या कथा। किन्तु गमि धातोः अर्थः जातः यत् उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः। उत्तरदेश संयोगानुकूलः यः व्यापारः तज्जनकः व्यापारः इति गमि धातोः अर्थः विद्यते। तो यदा धातोः खण्डशः शक्तिः स्वीक्रियते, यदा धातोः खण्डशः शक्तिः स्वीक्रियते तदा उत्तरदेश संयोगानुकूल व्यापारः उत्तरदेश संयोगानुकूल व्यापारः इत्येकः अर्थः, अपरश्च तदनुकूलो व्यापारः इति द्वितीयः इति फलव्यापारौ धातुवाच्यौ इति सिद्धान्तस्य असंगतिरपि न भवति। दीक्षित मते धातुना खण्डशः एकैव शक्त्या खण्डशः उपस्थितिर्जायते। अतः तेषां मते विगलित अनुकूल व्यापारः फल गमि धातु स्थले णिज स्थले विगलित अनुकूल व्यापारः फलकोटौ प्रविष्टः, विगलित अनुकूल व्यापारः फलपदवाच्यः, अथ च तदनुकूलः यः व्यापारः सः व्यापारपदवाच्यः। यदा धातोः खण्डशः शक्तिः स्वीक्रियते तदा विगलित अनुकूल व्यापारः विगलित अनुकूल व्यापारस्य स्वातन्त्र्येण उपस्थितिः जाता। यदा च स्वातन्त्र्येण उपस्थितिः भवति तदा धातुपात प्रधानीभूत व्यापाराश्रयस्य कर्तृसंज्ञा भवितुम् अर्हति। किन्तु यदा फलावच्छिन्न व्यापारे धातोः शक्तिः स्वीक्रियते तदा गमि धातोः अर्थः किं भविष्यति? यद् उत्तरदेश संयोगानुकूल
उत्तरदेश संयोगानुकूल व्यापारावच्छिन्न व्यापारः अर्थात उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः इति विशिष्टे शक्ति विशिष्ट शक्ति स्वीकर्तॄणां मते द्वितीय व्यापार विशेषणीभूतम यद उत्तरदेश संयोगानुकूल व्यापार रूपात्मकं फलम तस्य स्वातंत्र्येण पृथक्त्वेन तत्र उपस्थितिः नास्ति अतः तदाश्रयस्य कर्तृसंज्ञा न भवितुमर्हति इति निष्कर्षः अत्र। अथ च खण्डशः शक्तिवादिनां भवतु भिन्नं मतम् अथ च विशिष्ट शक्तिवादिनामपि भिन्नं मतम् अस्ति। समुचितं किं वर्तते उभयोः मते स्वकीयं स्वकीयं प्रमाणं विद्यते अनुभवश्च विद्यते किन्तु एकः खलु नियमः यद् शक्यतावच्छेदकान्तरा घटकीभूता नहीं शक्ततावच्छेदकान्तरा घटकीभूता या आनपूर्वी सा आनपूर्वी एव शक्ततावच्छेदिका भवति। यथा वृषभ शब्दे वृषत्वमपि वृषभ शब्द घटकीभूतः वृष इति तन्निष्ठाया आनपूर्वी वृषत्व रूपा आनपूर्वी सा वृषभत्व रूप शक्ततावच्छेदकांतर घटकी भूता विद्यते अघटकी भूता न विद्यते अतः तया आनपूर्व्याः बोधकः यः शब्दः सः शब्दः अर्थोपस्थापकः न भवति। सः एव शब्दः अर्थोपस्थापकः सः एव शब्दः तद आनपूर्वी विशिष्ट बोधकः शब्दः अर्थोपस्थापकः भवति। या शक्ततावच्छेदिका आनपूर्वी शक्ततावच्छेदकी शक्ततावच्छेदकी भूता तद शक्ततावच्छेदकी भूतांतरा घटकी भूता अर्थात तद घटकी भूता शक्ततावच्छेदिका आनपूर्वी न भवितव्या। प्रकृते की मायाति यद गम इत्यत्र का आनपूर्वी तो गम इत्यत्र आनपूर्वी विद्यते गमित्वित गमित्व रूपा या आनपूर्वी तद आनपूर्वी घटकी भूता एव शक्ततावच्छेदिका रूपा आनपूर्वी गमत्व रूपा इति। अतः किंतु शक्ततावच्छेदकांतरा घटकी भूता या आनपूर्वी भवति तया आनपूर्व्या विशिष्टः यः शब्दः तदानुपूर्वी विशिष्टः यः शब्दः सः शब्दः अर्थोपस्थापकः न भवति। अतः यदा कस्मादपि धातोः हेतुमति चैतन्येन सूत्रेण णिच् प्रत्ययः क्रियते णिच् प्रत्ययानन्तरं यदा सनातनता धातवः इत्यनेन सूत्रेण गमि धातु संज्ञा भविष्यति तदा णिच् प्रकृतिभूतः यः धातुः तेन धातुना अर्थस्य उपस्थितिः न भविष्यति किंतु संपूर्णेन अर्थस्य उपस्थितिः भविष्यति। अतः गमि धातुना एव उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापार रूपार्थस्य उपस्थितिः न तो तद घटकी भूतेन गम धातुना इति। एवं रीत्या कथं विध्यर्थत्वम् आगच्छति कथंच नियमार्थत्वम् इति इदानीम् उपस्थापयामि। एतावत् पर्यन्तं मया विध्यर्थकत्व पक्षे किं बीजं भवितुमर्हति अथ च नियमार्थत्व पक्षे किं बीजं भवितुमर्हति इति बीजम् एव मया कारणमेव मया उपस्थापितम्। इदानीं विध्यर्थत्व पक्षम् उपस्थापयामि। विचारयन्तु। यद् देवदत्तः ग्रामं गच्छति इति यज्ञदत्तः तं प्रेरयति अतः यज्ञदत्तः देवदत्तं ग्रामं गमयति। अत्र देवदत्तस्य कर्म संज्ञा विधानाय एव इदं सूत्रं विद्यते। तत्र कथं न पूर्वसूत्रेण कर्म संज्ञा भवितुमर्हति यतोहि भवन्तः गमि धातोः अर्थः स्वीकृतः यदुत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारः एवं अर्थे स्वीकारे कथं न कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण यथा देवदत्तः ग्रामं गच्छति इत्यत्र ग्रामस्य कर्म संज्ञा तथा देवदत्तं ग्रामं गमयति इत्यत्र
देवदत्तस्य कर्म संज्ञा कथं न भवितुमर्हति। तत् पूर्वोक्तं व्याख्यानं न विस्मर्तव्यं। यद् मया किम् उक्तं, यदा णिच् प्रत्ययः तदा गमि धातोः एव अर्थोपस्थापकः, न तु तत् प्रकृतिकेन गम धातुना अर्थोपस्थितिः। तो गमि धातोः यदा गमि धातोः कस्य या गमि धातुना कस्य अर्थस्य उपस्थितिः इति विचारणायाम् उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापार खंडशः शक्तिवादीनां मते उत्तरदेश संयोगानुकूल व्यापारस्यापि स्वातंत्र्येण उपस्थितिः अथ च तदजनक व्यापारस्यापि स्वातंत्र्येण उपस्थितिः। एवं सति यज्ञदत्तः देवदत्तं ग्रामं गमेति इत्यत्र द्वितीयः यः व्यापारः अर्थात प्रयोजक वृत्ति यः व्यापारः, तादृश व्यापार प्रयोज्य फलं किमस्ति? उत्तरदेश संयोगानुकूल व्यापारः। तद फल उत्तरदेश संयोगानुकूल अनुकूलः यः व्यापारात्मकं यद् फलं तस्य फलस्य आश्रयः विद्यते यज्ञदत्तः। अतः कर्म संज्ञा प्राप्ता। अथ च यतः उत्तरदेश णिच् प्रकृतिभूतः यः धातुः तस्य धातोः यः अर्थः णिच् सति जातः तत् फलकोट स च अर्थः फलकोटौ प्रविष्टः, किंतु स्वातंत्र्येण उपस्थितिः जाता। अतः णिच् प्रकृतिभूतः यः गम इति तस्य यः संयोगानुकूल व्यापारः तद् व्यापाराश्रयोपि देवदत्तः एव। अर्थात व्यापारः एव फलकोटौ प्रविष्टः। अथ च तस्य व्यापारस्य खंडशः शक्तिवादीनां मते तद् व्यापारस्य स्वातंत्र्येण उपस्थितिः। अतः स्वतंत्रः कर्ता इत्यनेन धातुपात प्रधानीभूत व्यापाराश्रयः कर्ता इत्यर्थकेन स्वतंत्रः कर्ता इत्यनेन सूत्रेण तस्य कर्तृसंज्ञापि प्राप्ता अथ च कर्म संज्ञापि प्राप्ता। तो यज्ञद अन्यन्तावस्थायाः यः कर्ता विद्यते तस्य कर्तुः कर्म संज्ञापि प्राप्ता खंडशः शक्तिवादिनां मते। अथ च कर्म संज्ञापि प्राप्ता यतोहि व्यापारः फलकोटौ प्रविष्टः। अतः फलाश्रयत्वेन कर्तृसंज्ञा प्राप्ता। स्वातंत्र्येण उपस्थितिसत्वात् तत्र कर्म संज्ञा कर्तृसंज्ञा प्राप्ता। फलकोटौ प्रविष्टत्वात् कर्म संज्ञापि प्राप्ता। उभयोर्मध्ये किं भाव्यमिति जिज्ञासायाम् उक्तं दीक्षितेन यद् परत्वात् अनतरंगत्वात् उपजीव्यत्वाच्च कर्तृसंज्ञैव। अर्थात कर्तृसंज्ञायां परत्वं विद्यते, कर्तृसंज्ञायाम् अंतरंगत्वं विद्यते, कर्तृसंज्ञायाञ्च उपजीव्यत्वं विद्यते। तत्र परत्वं कथं तु स्पष्टमेव यत् धातुपाठे कर्तृसंज्ञा विधायकं यद् सूत्रं वर्तते स्वतंत्रः कर्ता इति सः तत् सूत्रं परत्वेन विद्यते। अतः परत्वात् कर्तृसंज्ञा। अनतरंगत्वं कथमस्ति? तो अनतरंगत्वस्य इदं कारणं विद्यते यद् णिच् प्रकृतिभूतः यः गम तेन उपस्थापितः यः अर्थः तदाश्रयत्वेन कर्तृसंज्ञा प्राप्ता। अथ च कर्म संज्ञायां णिज् सहितस्य आवश्यकता णिज् विशिष्टस्य आवश्यकता भवति। अतः कर्म संज्ञायां निमित्तं णिज् विशिष्टं कर्तृसंज्ञायां च निमित्तं णिज् रहितम्। अतः कर्म संज्ञायाः जन्निमित्तं तन्निमित्तान्तरभूतमेव निमित्तं विद्यते कर्तृसंज्ञायाः। अतः अंतर्भूतनिमित्तकत्वम् अनतरंगत्वमिति अनतरंगलक्षणदिशा कर्तृत्वे अनतरंगत्वमपि विद्यते। एवमेव उपजीव्यत्वम् इति हेतोः इदं तात्पर्यं यद् कारणत्वम् अर्थात कर्तृसंज्ञाम् उद्दिश्य कर्म संज्ञा न भवति, किंतु कर्म संज्ञायाः कृते कर्तृत्वम् आवश्यकं। कथं? कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयस्यैव
कर्म संज्ञा विधीयते। अतः यावद् कर्तृवृत्ति व्यापारः न भविष्यति तावत् कर्तृवृत्ति व्यापार प्रयोज्यस्य कर्म संज्ञा न भवितुमर्हति। अतः कर्तृसंज्ञायां हेतुत्रयं विद्यते, परत्वम् अथ च अनतरंगत्वम् अथ च उपजीव्यत्वम्। परन्तु विचारयन्तु, यत्र परत्वं विद्यते तत्र परत्वस्य बलवत्वे बीजं किम्? तो परत्वस्य बलवत्वे बीजं विद्यते विप्रतिषेधं परं कार्यं। यत्र पूर्वशास्त्रस्य प्राप्तिः अथ च तदपेक्षया परशास्त्रस्य प्राप्तिः उभयोः शास्त्रयोः एक कालावच्छेदेन उद्देश्यतावच्छेदकाक्रांतिः विद्यते, तदा विप्रतिषेधे परं कार्यमिति सूत्र प्रामाण्यात् पर कार्यस्यैव पर कार्य विधायकस्यैव सूत्रस्य प्रवृत्तिर्जायते। अतः अत्र परत्वे बलवत्वे बीजमस्ति विप्रतिषेधे परं कार्यम्। यत्र किंचित कार्यम् अनतरंगम किंचित च कार्यं बहिरंगम, तदा उभयोर्मध्ये किं भवितव्यं कस्य बलवत्वं तदा असिद्धं बहिरंगम अंतरंगे इति परिभाषा विद्यते। यद अनतरंग बहिरंगयोः मध्ये अनतरंगस्यैव कार्यस्य विधानं कर्तव्यम्। अतः बहिरंग अनतरंगयोर्मध्ये अनतरंगस्य बलवत्वे कारणं विद्यते, बलवत्वे कारणं असिद्धं बहिरंगम अनतरंगे इति परिभाषा। उपजीव्यत्वात् उपजीव्यत्व रूपः यः हेतुः तस्मिन् हेतौ बलवत्वे किं बीजं? तत्रापि बलवत्वे बीजं विचारणीयं। तो तत्र बलवत्वे बीजं मम दृष्ट्या इदमेव अस्ति, यदि एका परिभाषा विद्यते सन्निपात लक्षणोर्विधि अनिमित्तं तद्विघातस्य, अर्थात उपजीव्य विरोधः न न्याय्यः इति तस्याः परिभाषायाः मूलम्। उपजीव्य विरोधः न न्याय्यः। अत्र उपजीव्यत्वं विद्यते कर्तृत्वे, उपजीवकत्वं च विद्यते कुत्र कर्मणि, अतः उपजीव्य विरोधः न न्याय्यः। इदमेव उपजीव्यत्वस्य बलवत्वे कारणम् इदमेव विद्यते यद् उपजीव्य विरोधो न न्याय्यः। उपजीव्य शब्दे यदा कर्तर्यत् प्रत्ययः उपसर्गक जीव धातोः यदा बाहुल्कात् कर्तर्यत् प्रत्ययः तदा उपजीव्य पदेन कारणस्य ग्रहणं, यदा कर्मणि यत् प्रत्ययः तदा उपजीव्य पदेन कार्यस्य ग्रहणं भवति। यदि उपजीव्य पदेन कारणत्वं स्वीक्रियते, उपजीव्य पदेन कारणत्वं अंगीकर्तुमिच्छति चेत तदा अत्र कर्तर्यत् प्रत्ययः कर्तव्यः। यदि उपजीव्य पदेन कार्यस्य ग्रहणम् इच्छति भवान् तदा कर्मणि यत् प्रत्ययः कर्तव्यः। अतः अत्र कर्तरि यत् प्रत्ययं कर्तरि रूपे अर्थे यत् प्रत्ययस्य विधानं कृत्वा उपजीव्य पदेन मया कारणं स्वीकृतम्, उपजीव्यं कारणं। तो कर्म संज्ञायाः कारणं किमस्ति? कर्तृसंज्ञा। यतोहि यावद् कर्तृवृत्ति व्यापारः कर्तृसंज्ञा न भविष्यति तदा तावत् तद्वृत्ति व्यापार प्रयोज्यस्य कर्म संज्ञा न भविष्यति। एवं रीत्या णिजन्त स्थले यस्य सूत्रेण कर्म संज्ञा गतिबुद्धि सूत्रेण कर्म संज्ञा भवति तस्य कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्म संज्ञा न भवितुमर्हति। यतोहि परत्वात् कर्म संज्ञायाः बाधा भविष्यति, अनतरंगत्वात् अथ च उपजीव्यत्वात् कर्म संज्ञायाः बाधा भविष्यति। एवञ्च तत्र कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्म संज्ञायाः अभावे गतिबुद्धि इत्यनेन सूत्रेण कर्म संज्ञायाः विधानं कर्तव्यम् इति ये जनाः कर्तुरीप्सिततमं कर्म इदं सूत्रं विध्यर्थकत्वेन स्वीकुर्वन्ति तेषां
तेषां जनानां इदमेव अयमेव आशयः। नियमार्थत्वं कथं? तो नियमार्थत्व पक्षेपि इदं बीजं वक्तव्यं यद इदं तु सत्यं यदि गमि धातोः अर्थात धातोः यदा शक्तिः विशिष्टे स्वीक्रियते अर्थात फलावच्छिन्ने व्यापारे, तो यदा गमि धातोः शक्ति तस्मिन्नेव अर्थे उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापार, किंतु उत्तरदेश संयोगानुकूल व्यापारस्य अथ च तदनुकूल व्यापारस्य च पृथक्त्वेन उपस्थितिः न भवति, खण्डशः उपस्थितिः न भवितुमर्हति, किंतु विशिष्टे एव शक्तिः। यदा विशिष्टे शक्तिः स्वीक्रियते तदा उत्तरदेश संयोगानुकूल व्यापारः यः व्यापारः यस प्रवेशः फलकोटौ जातः तस्य स्वातन्त्र्येण उपस्थितिरभावात् तद व्यापाराश्रयस्य कर्तृसंज्ञा न भवितुमर्हति। यदा कर्तृसंज्ञा न भविष्यति तदा परत्वात् अनतरंगत्वात् उपजीव्यत्वाच्च कर्तृसंज्ञा इति कारणत्रयमपि न वक्तुं शक्यते। पुनः अमुं विषयम् उपस्थापयामि, पुनः अमुं विषयं निवेदयामि यत् यदा धातोः नागेश मते फलावच्छिन्न व्यापारे शक्तिः तदा गमि धातुना उत्तरदेश संयोगानुकूल व्यापारानुकूल व्यापारस्य विशिष्टे शक्तिः विद्यते। विशिष्ट शक्तिवादिनां मते णिजर्थः यः व्यापारः तद्व्यापार प्रयोज्यं यत् उत्तरदेश संयोगानुकूल व्यापारात्मकं फलम् तद फलाश्रयस्य तद व्यापार रूप फलाश्रयस्य कर्तृसंज्ञा न भवितुमर्हति स्वातन्त्र्येण उपस्थितेः अभावात्। तो यदा कर्तृसंज्ञायाः प्राप्तिरेव नास्ति तदा परत्वात् उपजीव्यत्वात् अनतरंगत्वात् कर्तृसंज्ञा इति कथनमेव निरर्थकम्। तथा च कर्तृसंज्ञायाः अभावे द्वितीय व्यापार निजर्थ व्यापार जन्य व्यापार प्रयोज्य फलाश्रयस्य देवदत्तस्य अर्थात अन्यन्तावस्थायाः कर्तुः कर्तृभूतस्य देवदत्तस्य कर्म संज्ञापि कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण भविष्यति। अथ च णिच प्रकृतिभूत गम धातु व्यापार प्रयोज्यं यत् फलं संयोग रूपं फलं तद फलाश्रयस्य ग्रामस्य कर्म संज्ञापि कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण भविष्यति। उभयोः कर्म संज्ञा अर्थात प्रयोज्यस्य प्रयोजकस्य च अर्थात ग्रामस्य अथ च प्रयोज्यस्य उभयोः कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेणैव कर्म संज्ञा भविष्यति। इदं सूत्रं व्यर्थं सत् ज्ञापयति यत् सूत्रे ये धातवः पठिताः तेषां धातूनां समभिव्याहारे एव णिच प्रत्यय स्थले कर्म अन्यन्तावस्थायाः यः कर्तुः तस्य ण्यन्तावस्थायां कर्म संज्ञा भवति। अर्थात एतत् सूत्रस्य यत्र उद्देश्यतावच्छेदका क्रांतिः विद्यते तत्रैव कर्म अन्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्म संज्ञा भविष्यति। यत्र एतत् सूत्रस्य उद्देश्यतावच्छेदका क्रांतिः न विद्यते तत्र अन्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्म संज्ञा न भविष्यति। तो अस्य सूत्रस्य उद्देश्यतावच्छेदका क्रांतिः कुत्र विद्यते? तो गत्यर्थक धातु समभिव्याहारे बुद्ध्यर्थक प्रत्यावसानार्थक धातु समभिव्याहारे शब्द कर्मक धातु समभिव्याहारे अथ च अकर्मक धातु समभिव्याहारे उद्देश्यतावच्छेदका क्रांति। अतः एतदस्थले एव कर्म संज्ञा भविष्यति। गतिबुद्धि इत्यनेन सूत्र कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण यन्तस्थले तद अतिरिक्त स्थले कर्म संज्ञा नैव भविष्यति। तस्य फलं किं भवति? यद् देवदत्तः ओदनं पाचयति यज्ञदत्तः तं
पचन्तं देवदत्तं प्रेरयति, अतः यज्ञदत्तः देवदत्तेन ओदनं पाचयति इत्यत्र देवदत्तस्य प्रयोज्य कर्तुः कर्म संज्ञा न भवति। उभयेषां मते, येषां मते इदं सूत्रं विध्यर्थकत्वम् अस्ति, इदं सूत्रं येषां मते इदं ये जनाः इदं सूत्रं विध्यर्थकत्वेन स्वीकुर्वन्ति, तेषां मतेपि यज्ञदत्तः देवदत्तेन ओदनं पाचयति इत्यत्र कर्म संज्ञा न भवति प्रयोज्य कर्तुः। तत्र कारणं तत्र इदं कारणं यद् अत्र कर्म संज्ञा विधायकम् अनुशासनमेव नास्ति। किं तात्पर्यम्? अर्थात् ये जनाः विध्यर्थकत्वं स्वीकुर्वन्ति तेषां मते एतद् सूत्रे यानि पदानि सन्ति, अर्थात् गत्यर्थकाः, बुद्ध्यर्थकाः, प्रत्यावसानार्थकाः, अर्थात् उद्देश्यतावच्छेदकाक्रान्तिः यत्र विद्यते तत्रैव कर्मसंज्ञा भविष्यति। नागेश मते च कर्मसंज्ञायाः ज्ञापनेन निवृत्तिः भविष्यति। अतः नागेशेन यदा फलावच्छिन्न व्यापारे अर्थात विशिष्टे शक्ति स्वीकृता धातोः तदानीन्तन काले णिच प्रकृतिभूतस्य स्वातन्त्र्येण उपस्थितेरभावात् कर्तृसंज्ञायाः अभावे परत्वम् अंतरंगत्वम् उपजीव्यत्वं चेति कारणत्रयस्य प्रतिपादनमेव असंगतम् इति कृत्वा पूर्वसूत्रेण कर्तुः इत्यनेन सूत्रेण कर्म संज्ञायां जातायां सिद्धे सति आरभ्यमाणः विधि नियमाय कल्पते इति सिद्धान्तमादाय इदं सूत्रं नियमार्थकम् इति नागेशस्य अभिप्रायः। तस्मिन् एव अभिप्राये किंचित नागेशस्य अभिप्राये यद्यपि लाघवः अस्ति इति अनुभूयते। तत्र कारणं किमस्ति? यतोहि यदि विशिष्टे शक्तिः न स्वीक्रियते तदा सक्ततावच्छेदकांतरा घटकी भूता या सक्ततावच्छेदिका अनुपूर्वी इति नियमस्य बाधा भविष्यति। अतः नागेश मते लाघवः इति अहम् अनुभवामि। भवतु एवं रीत्या इदं सूत्रं नियमार्थकं विध्यर्थकं च भवतु। अयमेव विषयः उपस्थापितः वर्तते यद् णिजर्थ व्यापारे शाब्दी प्रधानता विद्यते, अर्थ च आर्थी प्रधानता विद्यते। तो शाब्दी प्रधानता इत्यनेन किं तात्पर्यम्? अर्थात् यह णिजर्थ व्यापारः सः न कुत्रापि विशेषणं भवति, किन्तु धात्वर्थः यः व्यापारः माने णिच प्रकृतिभूतः यः व्यापारः सः व्यापारः णिजर्थे विशेषणं भवति। तत्र विशेषणं केन संबंधेन? तत्र अनुकूलत्वं यद्यपि प्रसिद्धः एव, किन्तु अन्यः अपि कश्चन संबंधः भवितुमर्हति इति अनुभवामि। सत् संबंधः कः? भवन्तः विचारयन्तु। यद् णिच प्रत्ययः प्रयोजकवृत्तिकर्तृत्वस्य निर्वाहकः, णिच प्रत्ययः प्रयोजकवृत्तिकर्तृत्वस्य निर्वाहकः, अथ च तत् प्रकृतिभूतः अर्थात णिजर्थः यः व्यापारः सः व्यापारः प्रयोजकवृत्तिकर्तृत्वस्य निर्वाहकः। णिज प्रकृतिभूतः यः गम विद्यते, णिज प्रकृतिभूतः यः धातुः विद्यते, तद्धात्वर्थः यः व्यापारः सः प्रयोज्यकर्तृत्वस्य निर्वाहकः। प्रयोजकवृत्ति यद् कर्तृत्वं तद कर्तृत्व निरूपितम एव प्रयोज्यवृत्ति कर्तृत्वम्, अतः स्वनिरूपित निर्वाहकत्व रूपोपि संबंधः अत्र भवितुम् अर्हति। भवतु नाम
एवं रीत्या अस्य सूत्रस्य नियमार्थता विध्यर्थता च प्रतिपादितम् अस्माभिः। अस्य सूत्रस्य उदाहरणानि कानि सन्ति, तेषु उदाहरणेषु कथं लक्षणस्य संगमनं भविष्यति इति विचारः आगामी सप्ताहे अहम् उपस्थापयामि। सूत्रविषयिणी या चर्चा अस्ति, सा चर्चा लाघवेन मया उपस्थापिता। यद्यपि बहुविचारः कृतः विद्यते, सः विचारः इदानीं नोपस्थापयामि विस्तारभिया। यतो हि सिद्धान्तकौमुदी ग्रन्थः वर्तते, सिद्धान्तकौमुदी, अतः तद्दिशा एव मया विचारः उपस्थापितः। सूत्रे यानि उदाहरणानि, तेषाम् उदाहरणानां विषये आगामी सप्ताहे चर्चां करिष्यामि इति। नमो नमः। धन्यवादाः सर्वेषां कृते।